वेदांत विज्ञान सुनित्यदार्था संन्यास योगाध्ययसो सतत्वा ते ब्रह्मलोके तु परा अन्धकारे परावृतात् परिमुच्यन्ति सर्वे तत्रं विपापं परमेत्तभूतं यत्पुण्डरीकं पुरमध्यजगतं तत्राभिजग्रं गगनं विदोदकस्मिन् यदन्तः स्तुपासितम्यं सद्गुरु साईनाथ स्वामिने नमो नमः सुस्वागते पुष्पहारं समर्पयामि ओम असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यदपदायतनं वेद आयतनवान् भवति आपो वा मुष्यदपदायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति सद्गुरु साईनाथ स्वामिने नमः नित्य चरण कमलालयो वेदोक्त मंत्र पुष्पांजलिः मधुवातारुधायते मधुभ्यरन्ति सिन्धवः माध्येन सन्धोषधेः मधुरक्तमुदोषधि मधुमत्पार्थिवमृदः मधुद्यौरस्तुनप्रिदा मधुमाह्नो वनस्पतिर्मधुमागमस्तु सूर्यः ओम कैलासशिखरे रम्ये शङ्करस्य शिवालये देवता तत्कमो दन्धे तन्मे मनः शिवसङ्कल्पमस्तु सदा शिवसमारम्भां श्रीकण्ठाचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्री सच्चिदानन्द सद्गुरु साईनाथ महाराज की